रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतयापते नमः। सर्वेभ्यो नमो नमः। अहमस्मि आदित्य भोय। अहम सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य जम्बूस्य श्री रणवीर परिसरस्य शिक्षाशास्त्री विद्याशाखायाः प्रथमसत्रार्धस्य छात्राध्यापकः अस्मि। मम अनुक्रमाङ्क 2। मम मार्गदर्शक डॉक्टर विवेक कुमार गोस्वामी महोदयः। समसामयिक भारतं शिक्षा च इति प्रथमपत्रस्य वैदिककालीनशिक्षायाः अंश अधिकृत्य किञ्चित् वदामि। वैदिकशिक्षा सर्वप्राचीनशिक्षा अयं शिक्षा वर्तते। अस्य शिक्षायाः उद्देश्यं भवति ईश्वरभक्ति, धार्मिकभावनायाः विकासः, चारित्रिकनिर्माणं, व्यक्तित्वस्य विकासः, सामाजिक उत्तरदायित्वस्य निर्वहणं, सामाजिककुशलतायां बुद्धिः, राष्ट्रियसंस्कृतेः संरक्षणम् इति। शिक्षणसंस्था पूर्वकाले शिक्षार्जनं कर्तुं गुरुकुलः, आश्रमः, पाठशाला, चरणः, घटिका, परिषद्, सम्मेलनं, चककः, विद्यापीठं, राजसभाः इत्यादीनाम् आसन्। एतासु संस्थासु विद्याध्ययनस्य अध्यापनादिकं ब्रह्मानन्देन प्रचलति स्म। गुरुकुलपद्धतिः वैदिककाले शिक्षायाः प्रमुखः विशेषता गुरुकुलपद्धतिः आसीत्। तदानीन्ते गुरुकुलाः नगरस्य नद्याः वा समीपे आसन्। तस्याः ब्रह्मचारिणः समीपस्थानं ग्रामात् शिक्षावृत्ति कृत्वा विद्याध्ययनं कुर्वन्ति स्म। तदानीं विद्यारम्भसंस्कारः, उपनयनं संस्कारः, समावर्तनं संस्कारः इत्यादयः संस्काराः गुरुकुलादौ प्रचलिताः स्म। वैदिककालीनशिक्षायाः प्रारम्भः उपनयनसंस्कारात् अनन्तरं भवति। अयम् उपनयनसंस्कारः ब्राह्मणानां गर्भाष्टमे वर्षे भवेत्। वैदिककालीनशिक्षायाः पाठ्यक्रमः पुराकाले छात्राणाम् अध्ययनार्थं 4 वेदाः साङ्गपाङ्गपुराणादिकम् आसीत्। शिक्षणपद्धतिः वैदिककालीनशिक्षणपद्धतिः प्रायः मौखिकी आसीत्। तस्मिन् काले वेदानाम् अपरिचयत्वात् वेदमन्त्राणां लेखनं निषेधकार्यम् आसीत्। एतदर्थं वेदमन्त्राणां शुद्धोच्चारणं कण्ठस्थीकरणे च प्रभुतं बलं दीयते स्म। शिक्षणपद्धतेः व्याख्यानं, प्रवचनं, वादविवादः, शास्त्रार्थं, शङ्कासाधनं, प्रश्नोत्तरं, तर्कः इत्यादीनां महत्त्वं स्थानम् आसीत्। अनन्तरं वैदिककालीनसंस्कारव्यवस्थाः। वैदिककाले 16 संस्काराः आसीत्। तानि भवति गर्भाधानं, पुंसवनं, सीमन्तोपनयनं, जातकर्मः, नामकरणं, निष्क्रमणम्, अन्नप्राशनं, चूडाकरणं, कर्णभेदः, विद्यारम्भः, उपनयनं, वेदारम्भः, केशान्तसंस्कारः, समावर्तनं, विवाहः, अन्त्येष्टि इति 16 संस्काराः आसीत्। अनन्तरं भिक्षाटननियमः। ब्राह्मणश्चेत् भवेत् शब्दस्य आदौ प्रयोगः, क्षत्रियश्चेत् मध्ये प्रयोगः, वैश्यश्चेत् अन्तिमे प्रयोगः विधेयः। ब्राह्मणानां नामादौ समः, क्षत्रियस्य वर्मः, वैश्यस्य गुप्तः, शूद्रस्य दासः इति विधातव्यम्। गुरुः प्राचीनकाले त्रिविधः आसीत्, यथा आचार्यः, उपाध्यायः, गुरुश्चेति। गुरुशब्दस्य अर्थः गिरति, सञ्चति, कन्नयोः ज्ञानमृतमिति गुरुः। गृह्णाति, उपदिशति, धर्मदिहस्यमिति गुरुः। गकारः सिद्धिदः प्रोक्तः, रेफः पापस्य हारकः। उकारो विष्णुरव्यक्तः, स्त्रितयात्मा गुरुः परः। पुनश्च गुरुशब्दस्त्वम् अंधकारः स्यात्। रुशब्दस्य निरोधकः अंधकारनिरोधित्वात् गुरुरीत्या विधीयते। यः ब्राह्मण उपनयनसंस्काराः पूर्वादिकं साङ्गं वेद पठयति सः आचार्य इति उच्यते। अनन्तरं शिष्यः। प्राचीनकाले शिष्यः सर्वतः गुरुं पूजयन्तः आसन्। शिष्यस्य छात्रः, विद्यार्थी, अन्तेवासी इत्यादयः पर्यायवाचिनः शब्दाः आसन्।
शास् धातुः शासितं योग्यः इत्यस्मिन् शिष्यस्य शब्दः निष्पन्नं विद्यामर्थयते तच्छलिः विद्यार्थी अन्ते गुरोः समीपे वसति इति अन्तेवासी एवं प्रकारेण शब्दानां व्युत्पत्तिमार्थं स्वीक्रियते। छात्राः द्विविधाः दण्डमानवाः अन्तेवासिनश्च। धन्यवादः।